क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषध अस्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरीताय सर्वदिक्षोभणकराय हुं भट् ब्रह्मणे परं ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषध अस्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरीताय सर्वदिक्षोभणकराय हुं भट् ब्रह्मणे परं ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषध अस्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरीताय सर्वदिक्षोभणकराय हुं भट् ब्रह्मणे परं ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषध अस्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरीताय सर्वदिक्षोभणकराय हुं भट् ब्रह्मणे परं ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषध अस्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरीताय सर्वदिक्षोभणकराय हुं भट् ब्रह्मणे परं ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय। पुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषध अस्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरीताय सर्वदिक्षोभणकराय हुं-भट्-ब्रह्मणे परं ज्योतिषे स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परं पुरुषाय परमात्मने परकर्म मन्त्रयन्त्रौषध अस्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय। ॐ नमो भगवते महासुदर्शनाय दीप्त्रे ज्वालापरीताय सर्वदिक्षोभणकराय हुं-भट्-ब्रह्मणे परं ज्योतिषे स्वाहा।